इन्द्रस्तोत्रम्। नन्द उवाच। इन्द्रः शूरपतिः शक्रो दितिजः पवनाग्रजः सहस्राक्षो भगाङ्गश्च कश्यपाङ्गज एव च बिडोजाश्च सुनाशिरो मरुत्वान् पाकशासनः जयन्तजनकः श्रीमा शचीसो दैत्यशूदनः वज्रहस्त्रकामशखो गौतमी व्रतनाशनः वृत्रहावाशवश्चैव दधीची देहभिक्षुकः विष्णुश्च वामन भ्राता पुरुहूतः पुरन्दरः दिवस्पतिः शतमखः श्रुत्रामा गोत्रविद्विभुः लेखर्षवो बलारात्रिर्जम्बभेदीशुराश्रयः शक्रन्दनो दुश्च्यवनस्तुराशा मेघवाहनः आखण्डलो हरिहयो नमूचि प्राणनाशनः वृद्धस्रवा बृखश्चैव दैत्यदर्पनिषूदनः 46 नामानि पापघ्नानि विनिश्चितं स्तोत्रमेतत् कौथुमोक्तं नित्यं यदि पठेन्नरः महाविपत्तौ शक्रस्तं वज्रहस्त्रक्षरक्षते अतिवृष्टिशिलावृष्टि वज्रपाताश्च दारुणः कदाचिन्भयं तस्य रक्षिता वशवः स्वयं यत्र गेहे स्तोत्रमिदं यदश्च जानाति पुण्यवान् न तत्र वज्रपतनं शिलावृष्टिश्च नारद। इति श्रीब्रह्मवैवर्तपुराणे श्रीकृष्णजन्मखण्डे इन्द्रस्तोत्रं सम्पूर्णम्।